प्रतिशतन्ति दीर्घमायुर्मरुतजेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतन्ति दीर्घमायुः यशस्मिन् यशसे ममर्पजेन्द्रावते मम जते मिहावः अयं मूर्धा परमेष्टे तवच्चास्तमानानामुत्तम श्लोकोऽस्तु सहस्रशेन च पुरुषः सहस्राक्ष सहस्रपात् तपोमिं विश्वतो वृत्वा हत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगो सर्वं यद्भूतं यच्च भव्यं तथामृतत्वश्चेशालः यदन्नेनातिरोहति एतावानश्च महिमा अतो यागुश्च पूरुषः पादोश्च विश्वभूतानि त्रिपादश्चामृतं दिवि त्रिपादोत्तपदे पुरुषः पादो देहाभवात् पुनः ततो विश्वं जक्रामत साधनानशने अपि तस्मात् विराजधायत विराजो अधिपूरुषः स जातोऽत्यरिष्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो ग्रीष्मयुष्मशरद्धभिः सप्तास्यादल्परिधयः त्रिसप्तसमितः कृताः देवायज्ञं तन्वानाः अभद्रन् पुरुषं वशो तन्मेघ्नं वरेदे प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्त साध्या ऋषयस्तये तस्मात् यज्ञात् सर्वहुतः संवृतं